श्रीपरमात्मने नमः। गुरुवायुपुराधीशं विष्णुं नारायणं हरिं वासुदेवं जगन्नाथं कृष्णं वन्दे जगद्गुरुम्। हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम्। శ్రీమన్నారాయణీయము దశమస్కంధ పరిచ్ఛేదము 49వ దశకము బృందావన విహారము. భవత్ప్రభావా విదురాహి గోపాః తరుప్రపాతాదికమత్ర గోష్ఠే అహేతుముత్పాతగణం విశంక్య ప్రయాతుమన్యత్ర మనోవితేనుః తత్రోపనందాభిధగోపవర్యో जगौ भवत्प्रेरणयैव नूनम् इतः प्रतीच्यां विपिनं मनोज्ञं बृन्दावनं नाम विराजतीति बृहद्वनं तत्खलु नन्दमुख्याः विधाय गौष्ठीनमथ क्षणेन त्वद्वन्वितद्वज्जननी निविष्टगरिष्ठयानानुगता विचेलुः अनोमनोज्ञध्वनिधेनुपालीखुरप्रणादान्तरतो वधूभिः भवद्विनोदालपिताक्षराणि प्रपीयनाज्ञायतमार्गदैर्घ्यम् निरीक्ष्य बृन्दावनमीश नन्दत् प्रसूनकुन्दप्रमुखद्रुमौघम् अमोदथाश्चाद्वलसान्द्रलक्ष्म्या हरिन्मणिकुट्टिमपुष्टशोभम् नवाकनिर्व्यूढनिवासभेदेष्वशेषगोपेषु सुखासितेषु वनश्रियं गोपकिशोरपाली विमिश्रितः पर्यगलोकथास्त्वम् अराळमार्गागतनिर्मलापां मरालकूजाकृतनर्मलापां निरन्तरस्मेरसरोजवक्त्रां कलिन्दकन्यां समलोकयस्त्वं मयूरकेकाशतलोभनीयं मयूखमालाशबलं मणीनां विरिञ्चलोकस्पृशमुच्चशृङ्गैः गिरिञ्च गोवर्धनमैक्षथास्त्वं समन्ततो गोपकुमारकैस्त्वं समन्ततो यत्र वनान्तमागाः ततस्ततस्तां कुटिलामपश्यः कलिन्दजां रागवतीमिवैकां तथाविधेऽस्मिन् विपिने पशव्ये समुत्सुको वत्सगणप्रचारे चरन् स रामोऽथ कुमारकैस्त्वं समीरगेहाधिपपाहि रोगात्। श्रीहरये नमः।